ॐ श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च। एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनी बहुशो निनाय नित्रात्यसौ त्वयि निलीय समन्स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहुर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राक्ब्रह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधन समास्ति तथापि सृष्टिः पञ्चाशदप्तमधुना स्ववयोर्धरूपम् एकं परार्थमतिवृत्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः शुषुप्तिकामस्त्वयि सन्निलीये जगन्ति च त्वज्जठरं समीयुः तदेदमेकार्णवमास विश्वम् तवैव शेषे फणिराजिशेषे जलैगशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य सत्वं जलगर्भशासिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु तदाथ दृष्टिम् ततस्त्वदीयातैनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् नलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् ततेततम्भोरुहकुट्मलन्ते कलेपरातोयपथे प्ररूढम् बहिर्निरितं परितस्फुरद्भिः स्वधामभिर्धान्तमलन्य कृन्तत् सम्फुल्लपत्रे नितरा विचित्रे तस्मिन् भवत् वीर्यधृते सरोजे सपत्नजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिल वेदराशिः अस्मिन् परात्मन्ननुपात्नकल्पे त्वमित्थमुत्थापितपत्नयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वासविष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ नवमं दशकं
जगत्सृष्टिवर्णनं स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदितमम्बुधापुदितमित्य नालोकयन् तदीक्षण कुतूहलात् प्रतिदिशौ विवृताननः चतुर्वदनतामकात् विकसदष्टदुष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् कयेष कमलोदरे महदि निस्सहायो ह्यहं कुतस्विदितमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरुढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्तुष्टवान् निवृत्य कमलोदरे सुघनिषण्ण एकाग्रधीः समाधिफलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरै दृढसमाधि बन्धोल्लसत्प्रबोध विशतीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्त्रदृशा व्यचष्ट परितुष्टधीर्भुजगभोग भागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुङ्मणिस्फुरित मेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं कलतलोल्लसत्कौस्तुभं वपुस्ततयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्वत्यमाशु मे भुवननिर्मित कर्मधाम् इति द्रुहिणवर्णितस्वगुणपंहिमा पाहि माम् लभस्व भुवनत्रयी रचनतक्षता मक्षतां गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटे तुतीर्यगिर दधा मुदितचेतसौ वेधसम् शतं कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोफलं मतिफलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवत्फलविजृम्भितः पवनपाद सीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथाविध कृपाभरो गुरुमरु पुराधीश्वर त्वमाशु परिपाहि मां गुरुतयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितफलोऽथ भवत्प्रसादात् अम्भोजयो निरुसृजत् किल जीवदेहान् स्थास्नो निभूर्ह मयानि तथा तिरश्चां चादिं मनुष्य निवहानपि देवभेदान् मिथ्याग्रहास्मि
मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधांश सृष्ट्वा उत्तामतामसपदार्थविधानदूनः तेने द्वितीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमाणाः त्वत्पादभक्तिरसिका जगृपूर्णवाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनि मृडो भवतेकदेशः नामानि मे कुरु पदानि चहा विरिञ्चे ख्यातौरुरोत किल तेन स रुद्रनामा एकादशाह्वयतया विभिन्नरूपं रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्तच्च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरन्तम् रुद्राभिसृष्टभयताकृतिरुद्रसङ्घ सम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजा सृजत् तपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवतीरितात्मा तस्याधसर्गरसिकस्य मरिचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायद भृगुश्च वसिष्ठतक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्तमञ्च वाणिविधाय विधिरङ्गज सङ्कुलोऽभूत् त्वत्तोधितैः सनकदक्षमुखैस्तनूजैः उत्तोधितश्च विरराम तमो विमुञ्जन् वेदान् पुराण निवहानभि सर्वविद्याः कुर्वन् निजानन गणश्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमधदेहमजो विभज्य स्त्रीपुंसभावमभजन्मनुतद्विधुभ्याम् ताभ्यां च मानुषकुलान् विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कथापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननात्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वरः प्रापुरतीतकक्ष्याः भवत्पितृषून् भवनौ विविक्षून् त्वात्सौ जयस्तान् विजयोऽप्यरुन्धां तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवताश्रयौ तौ
हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावध पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्मा उपेतमित्यात्तकृपण्यकादीः तदीयभृत्यावध काश्यपातौ सुरारिवीरावुदितौ जितौ द्वौ सन्ध्या समुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवाण्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथ अशेषलोकं पृशान्यरुन्धान् निजवासनान्धौ तयो हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियां शिलां सलिले निमज्य चचार गर्भात् विनतन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेशयं स्वां भक्तैक दृश्यस्य कृपानिधे त्वं निरुन्धिरोगान् मरुतालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरधो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां षष्ठारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सकसत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् आहा विभो जलमहन्नियबिबं पुरस्तात् अत्याभिमज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणै यदोऽस्य नासापुटा समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोध कुम्भि सदृशः समजृम्भथास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरकाः सकशूनुभिस्वैः कोसावचिन्त्य महिमा किरीरुत्थितो मे नासापुटातिमु भवेत् चितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सत्यो भवन् किल जगज्जिद् घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुर्भवन्तम् तत्स्तोत्रहर्षुलमणाः परिणत्य भूयः तोयाशयो विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोत्सिप्तवालधिरवाङ्मुख घोरघोणः तूर्णप्रतीर्ण जलदः परिघूर्ण दक्ष्णा स्तोत्रून्मुनीन् शिशीर्यण्णवतेरिथत्वम् अन्तर्जलं तदनु सङ्कुलन
चक्रचक्रं भ्राम्यन्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेन रसातलस्थान् आकम्पयन् वसुमती मगवेशयस्त्वम् दृष्ट्वा दैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिरीर्विभो त्वम् आपातु कानन विगनं विगनय्य सुरारिखेडान् दंष्ट्राङ्कुरेण वसुधा मदधा सलीलम् अभ्युद्धरन्नत् तराङ्तशनाग्रलग्न मुस्ताङ्कुराङ्कित इवाधि कपीवरात्मा उद्धूतघोरसलिलाञ्चलधीर्दञ्जन् किरीटावराकवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरणवर्णनं चेति 12 दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ 13 दशकं हिरण्याक्षवधवर्णनम्। हिरण्याक्षं तावद्वरद भवतन्वेषण परं चरन्तं सांवर्ते पयसि निज जङ्घा परिमिते भवद्भक्तो गत्वा कपटपरुधीर्नारदमुनिः शनैरुचे नन्दन् तनुजमपि निन्दं स्तव बलम् सा मायावी विष्णुहरति भवतीया वसुमती प्रभो कष्टं कष्टं किमितमिति तेनाभिकथितः नतन् क्वासौ क्वासा विधि समुनिना दर्शितपथः भवन्तं सम्प्रापद्धरन् धरमुद्यन्तमुदकात् अहो आरुण्योऽयं मृग इति हसन्तं बहुतरैः दृक्तैर्विध्यन्तं तिथिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्राशिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता वृथविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतो नदगतः नियुद्धेन क्रीडन् घडघडरवो गुष्ठवियता प्रणालोकौत्सुक्यान् मिलति सुरसङ्घे धृतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्ते तस्मिस्तव खलु गदा यान्तीति भुवः गदाघातात् भूमौ झटिति पतिताया महः भोः मृतुस्मेरास्यत्वं तदजनु तनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि तधानोरुचिषे तदशूलङ्कालप्रतिमरुषि दैत्ये विसृजति त्वयि चिन्तत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदितं स्त्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे वितदघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रकृतिभिरभिघ्नन्तमसुरं स्वपादाङ्कुष्ठेन श्रवणपदमूले निरवधीः महाकायः सोऽयं तव चरणपादप्रमथितः गलत्रक्तो वक्त्रातपतदृशिभिः शिलाघितकतिः तदा त्वामुत्तामप्रमदभरविद्योदिहृदयाः मुनीन्द्रासान्त्राभिस्तुतिभिरणवन्नध्वरतनुं त्वचिच्छन्दो रोमस्वपि कुशगणचक्षुषि घृतम्
चतुर्होताराङ्घ्रौ सृगपिवदने चोतर इडा ग्रहा जिह्वा यान्ते परपुरुषकरुणे च चमसाः विभो सोमो वीर्यौ वरद कलतेषेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरस विहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवतारवर्णनं त्रयोदशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्तमाख्यः द्रुहिणज्जाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं त्वामयुधं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्तमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवतीरितनारदोपदिष्टः समगात्कर्तममागतिः प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्तमोऽसौ भवदर्चननिर्वृतोऽपि तस्या दृढशुश्रूषणया तद्धौ प्रसादम् स पुनस्त्वदुपासनभावात् दयिता कामकृते कृते विमाने वनिता कुलसङ्कुलो नवात्मा व्यहरत्येव पथेषु देवहूत्या शतवर्षमधुव्यतीत्य सोऽयं नवकन्या समावाप्य धन्यरूपाः वनयान समुद्यतोऽपि कान्ताहितकृत्वज्जननोऽसुपो न्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरताया मथ देवदेवहूत्यां कपिलस्त्वमजा यथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्तमे प्रसन्ने मद सर्वस्वमुपादिशन् जनन्यै कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि मां कदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चदशं दशकं कपिलोपदेशकं मतिरिकगुणसक्ता भक्तकृत्येष्वसक्ता त्वमृतकृतपरुन्धे भक्तियोगस्तु शक्तिं महतनुकमलभ्या भक्तिरेवात्र साध्या
कपिलतनुहृदित्वं देवहूत्यै न्यगादीः प्रकृतिमहतहङ्काराश्च मात्रा च भूतानि कृतपितसाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुहृदित्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघै नाच्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनै साप्यपेयात् कपिलतनुहृदित्वं देवहूत्यै न्यगादीः विमलमतिरुपातैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषा युधाङ्गं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुहृदित्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरितो प्रख्यचित्तानुवृत्तिः भवति परमभक्ति सा हि मृत्योर्विजेत्री कपिलतनुहृदित्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्जितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनामय भक्तः कपिलतनुहृदित्वं देवहूत्यै न्यगादीः युवति जडः किन्नो चातबोधोऽप्यकाण्डे प्रसवकलितबोध पीडयोल्लङ्घ्य बाल्यं पुनरपि पतः मुह्यत्येव तारुण्यकाले कपिलतनुहृदित्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्वोपकामी मयि निहितमकामं कर्म तु तत्पदार्थं कपिलतनुहृदित्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगी सङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्राकुतीच्छाम् परम किमु बहुत्या त्वत्पादाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूय मयान्मे गुरुपवनपुरेश त्वयुपाधस्त्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशं नाम पञ्चदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते।